प्रभूतं कार्यमल्पं वा तन्नरः कर्तुमिच्छति। सर्वारंभेण तत्कार्यं सिंहादेकं प्रचक्षते। सिंहवत् क्रियाशीलाः सन्तः पूर्ण शक्त्या युक्त्या च संस्कृत कार्यक्रम विशेषाय संलग्नाः वार्तावली गण सदस्याः वयं पुनरेकदा विशिष्टे एतस्मिन् 400तमे अंके उपस्थिताः स्मः। अत्र आदौ अहं गवीश द्विवेदी स्वागतं करोमि भवतां सुधी दर्शकानाम्। 15,200 आरब्धः एषः हि वार्तावली कार्यक्रमः 8 वर्षाणि प्रपूर्य अद्य 400तमम् अंकं प्रस्तुवन् अस्ति इति सर्वेभ्यः हर्षविषयः। हर्षान्विता अहं लता वशिष्ठः अपि अभिवादये सर्वान्। दर्शकाः, प्रथमाङ्कतः सततं क्रियावान् अस्ति अस्माकीनः वार्तावलीगणः। एतेन हि केन्द्रज त्रिज्या प्रविधि व्यास प्रभागेषु प्रत्यङ्कं नूतनं विशिष्टं च कर्तुं यतितम्। न केवलं यतितं गवीश, सर्वथा नूतनत्वं साधितमपि। नित्यम् अनुसन्धानरतस्य क्रियाशीलस्य च गणस्य साफल्यमेव एतत् यत् पुनरेकवारं नूतनम् अभिनवं च सुभाषितम् आदाय अत्र वयम् उपस्थिताः स्मः। दर्शकाः, एतदस्ति 400तमाङ्कीयं सुभाषितम्। न वेषधारणं सिद्धे कारणं न च तत्कथा क्रियैव कारणं सिद्धे सत्यमेतन्न संशयः। सिद्धि का कारण न तो योगियों का वेश धारण करना है और न ही योग का कथन मात्र। सिद्धि का कारण तो क्रिया है और यह ही निश्चित सत्य है। The reason for achievement is neither wearing the dress of yogis nor just the statement of yoga. Action is the cause of accomplishment, and this is a definite truth. क्रियैव कारणं सिद्धेः। क्रिया सिद्धिः सत्त्वे भवति महतां नोपकरणे इत्येतादृशानि सुभाषितानि अस्मानपि सदैव मार्गं निर्दिशन्ति। आम्, तस्मादेव एतेषां सुभाषितम् इति संज्ञा। वस्तुतः जगति विद्यमाना प्रत्येकमपि घटना सर्वान् शिक्षयति। अतः सततं स्वज्ञानवर्धनाय समाचारादीन् पश्यामः वयम्। प्रदर्शयामः च अधुना भवतः सर्वाः गतसाप्ताहिकी हि प्रमुखाः घटनाः प्रवाहि वार्ता माध्यमेन। प्रधानमन्त्री नरेन्द्र मोदी उत्तर प्रदेश, छत्तीसगढ़, तेलंगाना, राजस्थान राज्यानां यात्रां सम्पाद्य प्रायः 50,000 कोटि रूप्यकात्मिकाः उप 50 परियोजनाः उपायनीकृतवान्। गीता प्रेस इत्येतस्य मुद्रणालयस्य शताब्दिवर्ष समापन समारोहे अपि प्रधानमन्त्री समुपस्थितः। सः उक्तवान् यत् गीता प्रेस इत्येतत् मुद्रणालयं न केवलं संस्थामात्रमस्ति, अपितु एतत् जीवन्तास्था अस्ति। प्रधानमन्त्रिणः नरेन्द्र मोदिनः अध्यक्षतायां शंघाई सहयोग संघटनस्य 23 शिखर सम्मेलनं दृश्यश्रव्य प्रणालिकया सञ्जातम्। संघटनस्य सर्वे सदस्य देशाः सम्मेलने सहभागितां कृतवन्तः। पश्चिम बंगाले 73,000 त्रिस्तरीयं पञ्चायत् निर्वाचनाय मतदानं सम्पन्नम्। बृहत् संख्याकाः मतदातारः मतदानकेन्द्रेषु स्वमतदानस्य प्रयोगं कृतवन्तः। जुलाई मासस्य 11 दिनाङ्के परिणामः घोषयिष्यते। इंदिरा गान्ध्यान्ता राष्ट्रिय कला केन्द्रस्य भारत विद्या परियोजनया अथ अयोध्या शोध संस्थानेन संयुक्त रूपेण वैश्विक परिप्रेक्ष्य में श्रीराम इत्येतस्मिन् विषये अनतिचिरम् एकदिवसीयस्य अन्ताराष्ट्रियस्य सम्मेलनस्य आयोजनं कृतम्। अत्र देश विदेशतः आगतैः प्रबुद्ध विद्वद्भिः छात्रैः च शोधपत्र प्रस्तुति परिचर्चाभिः संस्कृतेः आधारभूत तत्त्वेषु अनन्यभूत श्रीरामस्य समीक्षा कृता।
पवित्र श्रावण मासस्य आरम्भः जातः। एतस्मिन् मासे भगवतः महादेवस्य विशेष पूजनं क्रियते। महादेवस्य नगर्यां काश्यां जलाभिषेकाय अतिमात्रं शिवभक्ताः प्राप्ताः। गंगायाम् आस्थावगाहनं च कृतवन्तः। उज्जैन नगरे तावत् महाकालेश्वर मन्दिरे भव्यं भस्मारति इति नीराजनम् अभवत्। प्रविशामः कार्यक्रमस्य अग्रिमे संवादात्मके च तृतीया प्रभागे। वार्तावल्याः तृतीया प्रभागे अद्य संवादातिथिः अस्ति कश्चन संस्कृतशास्त्र विशारदः, आधुनिक विधि विशेषज्ञः, कुशलः च प्रशासकः। एषः च अस्ति दिल्ली स्थितस्य श्री लाल बहादुर शास्त्री राष्ट्रिय संस्कृत विश्वविद्यालयस्य कुलपतिः प्रोफेसर मुरली मनोहर पाठकः। एतेन महोदयेन सह संवादं कुरुते अस्मत् सहयोगी नारायण दत्त मिश्रः। प्रिय दर्शकाः नमस्काराः। अद्य अस्मत् समक्षं राजते विशिष्टातिथिः प्रोफेसर मुरली मनोहर पाठकवर्यः, यः कुलपतिपदे सुशोभते श्री लाल बहादुर शास्त्री राष्ट्रिय संस्कृत विश्वविद्यालये। महोदय, प्रथमतः तु स्वागतं, नमः च अस्तु अत्र भवते। ममापि पक्षतः नमस्काराः भवतां समेषां कृते, वार्तावली कृते च। वस्तुतः भवान् संस्कृतशास्त्र धुरन्धरः अथ आधुनिक विधिशास्त्र विशेषज्ञः अपि। कथमिव एतत् मंजुल वैशिष्ट्यं यद्वर्तते व्यक्तित्वस्य भावत्कं कथमिव अन्यान् नाम प्रेरयति, कथमिव उपकरोति च इति तावत् अहं प्रथमतः ज्ञातुकामः। धन्यवादः। मम परिवेशः एतस्मिन् सन्दर्भे ध्यातव्यः। मम जन्म तादृशे कुले जातं यत्र विदुषाम् आवलिः आसीत्। मम पितामह पादाः दिवंगताः अधुना आचार्याः जयराम पाठक महाभागाः, ते शास्त्रार्थ महारथिनः आसन् काश्याः। तेषाम् उत्संगे मम लालनं पालनं च जातम्। अतः संस्कृत सूक्तीनां, संस्कृत सुभाषितानां प्रवेशः मम मनसि बाल्यकालादेव अजायत। तेषां प्रभावः समग्रेपि जीवने अद्यावधि मया अनुभूयते। तेन तादृशानि बहूनि वाक्यानि, बहूनि उदाहरणानि मनसि स्थापितानि, येषां माध्यमेन न्यायं प्रति, नैसर्गिक न्यायं प्रति मम मनसि काचन दृढा निष्ठा समजायत। यथा निंदन्तु नीति निपुणा यदि वास्तुवन्तु, लक्ष्मी समाविशतु गच्छतु वा यथेष्टम्, अद्यैव वा मरणमस्तु युगान्तरे वा, न्यायात् पथः प्रविचलन्ति पदं निधिरा। वाक्यमिदं मत् हृदये प्रविष्टं, साक्षात् प्रविष्टम्। अतः सकलेपि जीवने अहम् एतादृशमेव अनुष्ठानं प्रयासं विदधामि, यतो हि अहं कदाचिदपि कुत्रचिदपि न्यायात् पथः ईषदपि निवृत्तः न स्याम्। मदीयः द्वितीयः प्रश्नः वस्तुतः आधुनिक विधिशास्त्र विशेषज्ञताम् आश्रित्य एव अस्ति। यत् नाम बहवः विधयः, आधुनिकाः विधयः ये सन्ति, ते संस्कृतादेव उद्भूताः, संस्कृतशास्त्रादेव उद्भूताः, मीमांसा न्याय धर्मशास्त्रादिभ्यः। तर्हि नाम तथा विधयः ये वस्तुतः तत्र धर्मशास्त्रादिषु तु सन्ति, ततः निश्चिताः सन्ति, परन्तु अप्रसिद्धाः सन्ति। तादृशान् भवान् अत्र नाम विधीन् पुरस्कर्तुं शक्नोति? भवन्तः सर्वे जानन्ति, विश्वस्तरीया च न जानन्ति। याज्ञवल्क्य स्मृतिः सा अत्यन्तं प्रसिद्धा व्यावहारिकी च स्मृतिः वर्तते। तस्याः एका सुप्रसिद्धा टीका वर्तते मिताक्षरा नाम्नी, यस्याः प्रणेता अस्ति विज्ञानेश्वरः। भवन्तः जानन्त्येव, विज्ञानेश्वरः न केवलं कश्चन धर्मशास्त्रज्ञः आसीत्, अपितु सः न्यायाधीशः आसीत्। तात्कालिकः तस्मिन् काले सः न्यायाधीश पदे विराजित आसीत्। तस्य मिताक्षरा टीका न केवलम् उत्तर प्रदेशे, उत्तर भारते, अपितु सकलेपि देशे प्रमाणरूपेण स्वीक्रियते। अतः एतन् महन् महत्त्वम् अस्माकं वर्तते। एवमेव मीमांसा शास्त्रस्य चर्चा भवता कृता। वस्तुतः मीमांसा शास्त्रं तु वर्तते इंटरप्रिटेशन ऑफ स्टैट्यूट्स,
ये विनियमाः सन्ति, ये परिनियमावली या अस्ति, कस्यचन अपि न्यायस्य कस्यचन अपि विधेः परिनियमावली या अस्ति, तस्याः व्याख्यानं मीमांसा शास्त्रेणैव क्रियते। एवमेव न्यायशास्त्रं तत्र किं करोति, किम् उपकरोति वा, तत्र न्यायः सर्वत्र तार्किकतां ददाति, तर्कदार्ढ्यम् उपपादयति। अतः एतानि त्रीणि अपि शास्त्राणि महदुपकारीणि अस्माकं समाजे सन्ति, आसन्, सन्ति, स्थास्यन्ति च इति अहं निश्चप्रचं वक्तुं शक्नोमि। तत्र एकः ग्रन्थः, अपूर्वपि ग्रन्थः वर्तते, यत्र मम एल्.आर्. तिवारी महाभागः कश्चन विद्वान् अस्ति, यस्य ग्रन्थः अस्ति लीडिंग केसेज ऑन हिंदू लॉ इति आङ्ग्लभाषायां तस्य ग्रन्थः अस्ति। तस्मिन् ग्रन्थे प्रिवी कौन्सिल् द्वारेण ये निर्णयाः प्रदत्ताः सन्ति, समुपस्थापिताः सन्ति, तेषां समेषामेव निर्णयानां ये आधाररूपेण सन्ति सन्दर्भाः, ते सर्वे स्मृतिसमाश्रिताः सन्ति। अतः प्रत्येकं स्मृतेः नाम लिखित्वा तत्र तत्र निर्णयेषु उद्धृतं तेन अत्यन्तं महत्वपूर्णोऽयं ग्रन्थः। एतत् प्रतिपादितुं यत् भारतीय न्याय, आधुनिकी न्याय व्यवस्था या वर्तते, सापि प्राचीन धर्मशास्त्रं समाश्रित्यैव अवतिष्ठते। सश्लोकं कमपि विधिविशेषम् अत्र प्रस्तौति भवान्, यद्द्वारा प्रतीयेत यत् अयं यः आधुनिकः विधिः वस्तुतः तस्य आधारः स विधिः। भवन्तः जानन्ति, मन्ये 86-उत्तरैकोनविंशतिशततमे ख्रीष्टाब्दे यदा अहं प्रयाग विश्वविद्यालयस्य छात्रत्वेन आसम्, तदा सर्वोच्च न्यायालयस्य एकः निर्णयः स्त्रीधनविषये आगतः आसीत्। सः निर्णयः अस्माभिः छात्रत्वेन सः निर्णयः अधीतः। तत्र मनुस्मृतिः उद्धृता आसीत्। यावदहं स्मरामि, मनुस्मृतेः श्लोकः एकः तत्र उद्धृतः निर्णये आसीत्। स श्लोकः अस्ति, अध्यग्न्यध्यावाहनिकं दत्तं च प्रीतिकर्मणि भ्रातृमातृपितृदत्तं षड्विधं स्त्रीधनं स्मृतं। तेन न्यायाधीशेन मनुस्मृतिमाश्रित्य षड्विधं कन्याधनं स्त्रीधनं वा सम्यक् व्याख्यातं, तदनुगुणमेव न्यायोऽपि दत्तः। अन्तर्वैषयिकम् अध्ययनं नाम यथा योगः अस्ति, आयुर्वेदः अस्ति, अन्येपि ये तत्र विज्ञानछात्राः सन्ति, नाम IIT इत्यत्रत्याः भवन्तु वा अन्यत्र, तत्रापि अस्माभिः प्रयासो निष्ठितः। तत्र अस्मादेव वर्षात्, यः वर्षः प्रचलत् तावत् इदानीम् अस्माकं विश्वविद्यालये PG डिप्लोमा इन् योग एण्ड् नेचुरोपैथी, अत्र नेचुरोपैथी नास्ति, कश्चन तादृशः विद्वान् अपि नास्ति, किन्तु देहल्यां बहव्यः संस्थाः तादृश्यः सन्ति, यत्र गत्वा अस्माकं विद्यार्थिनः पठन्ति, प्रयोगं शिक्षन्ति, तस्य व्यवहारेपि तस्य स्थापनां करिष्यन्ति इति मत्वा अस्मादेव वर्षात् अयं पाठ्यक्रमः समारब्धः। अग्रिमेपि वर्षे किञ्चित् नावीन्यम् आविष्करोमीति मम मनसि दृढा निष्ठा वर्तते। अस्तु, तत्र संस्कृतशास्त्राणि बहूनि दुरूहाणि सन्ति इति आधुनिकेभ्यः तत्र नाम एतदेव नाम प्रकल्प्यते, तावत् चिन्त्यते, वारं वारं चिन्त्यते। तर्हि सरलमानकस्वरूपे सर्वं प्रापयितुं नाम अन्याः संस्थाः अपि कार्यं कुर्वन्ति, परन्तु भवद्दिशा अपि किञ्चित् नाम तत्र विचारविशेषः भवता नाम उपकल्पितः। अस्त्येव। वस्तुतः शास्त्रं तु किञ्चित् पृथक् वस्तु वर्तते, व्यवहारश्चापि पृथक् वर्तते, किन्तु शास्त्रव्यवहारयोरैक्यं यदि स्यात् तर्ह्येव समग्रमपि शास्त्रं समाजे प्रतिष्ठां प्राप्स्यति। अतः अस्मिन् सन्दर्भे संस्कृतभारतीपक्षतः बहु कृतं वर्तते। गत 40 वर्षेभ्यः तत्र चमुकशास्त्री महाभागाः तदानीम् आसन्, इदानीं दिनेश कामत महाभागाः सन्ति, तत्र चारुकिरण सलूजा महाभागाः सन्ति। एतैः सर्वैः मिलित्वा संस्कृतस्य शास्त्राणि यानि सन्ति, तेभ्यः शास्त्रेभ्यः सरलमानक संस्कृतरूपेण बहवः ग्रन्थाः समाजस्य दृष्टिपथे समानीताः सन्ति।
तत्र केषाञ्चन ग्रन्थानां नाम अस्ति संस्कृतस्य भाषा आयुर्वेदः पठन्तु, संस्कृतस्य भाषा विज्ञानं, संस्कृतस्य भाषा कृषि, संस्कृतस्य भाषा वास्तुशास्त्रम् इत्यादि अत्यन्तं सरलाः ग्रन्थाः सन्ति यान् पठित्वा ये जनाः अल्पमपि संस्कृतं जानन्ति तेपि जानीयुः, तत्र शास्त्रे प्रवेशं प्राप्नुयुः इति मे दृढं मनसि वर्तते। भारतसर्वकारेण अपि एतस्यां सरणौ बहु उपकृतं वर्तते। धन्यवादः आचार्याः। अत्र भवता 400तम्यै वार्तावल्यै नाम विशेषः अवसरः नाम कल्पितः, तत्र समयः प्रदत्तः, तदर्थम् अत्र भवते धन्यवादान् अहं समर्पयामि। जयतु संस्कृतं, जयतु भारतम् इति शम्। नमो नमः। उत्कृष्टम् एतं संवादं दृष्ट्वा भवन्तः दर्शकाः अवश्यं लाभान्विताः स्युः। अद्य खलु स्पर्धागीतस्य परिणामः उद्घोषणीयः। तालचलचित्रस्य प्रसिद्धस्य गीतस्य अस्य संस्कृतानुवाद प्रेषकेषु विजेता संवृत्तः सपरिष्कारः परं पुनरेकवारं गुरुग्रामवासी डॉक्टर CR नागपालवर्यः। महोदयाय वार्तावली गणपक्षतः हार्दिक शुभाभिकामाः। गीतमेतत् स्वरबद्धं कृतवन्तौ यशश्रीः अंकितसिन्हाः च। हृदिदं व्यग्रं हे मार्गे नयने हे, हृदिदं व्यग्रं हे मार्गे नयने हे, जीवनं दुष्करं वै स्वरो न तालो वै, आया हि श्याम तालेन तालं युगात्, हो तालेन तालं युगात्। हृदिदं व्यग्रं हे मार्गे नयने हे, जीवनं दुष्करं वै स्वरो न तालो वै, आया हि श्याम तालेन तालं युगात्, हो तालेन तालं युगात्। श्रावणेन अद्य तु परिक्लेदिताहं, हन्तस्वलज्जया निमज्जिताहम्। श्रावणेन अद्य तु परिक्लेदिताहं, हन्तस्वलज्जया निमज्जिताहं। जातैव शृङ्खला चिन्तयेयं स्थिता, किञ्चिन्नाशितं मया, किं नाशितं वै मया। मौनं किं ब्रूहि त्वं, मत्सार्धं दोलय त्वं, मम गत्या गतिं हि युतात्, हो तालेन तालं युतात्, हो तालेन तालं युतात्। मन्ये ज्ञातासि त्वं ममार्थे, मन्ये ज्ञातोऽस्मि अहं तवार्थे, मन्ये
ज्ञातासि त्वममार्थे मन्ये ज्ञातोऽस्मि अहं तवार्थे जानामि त्वामहं जानीहि मां त्वम् एहि दन्तिके हृदयस्य पथातुम् याहि तव दशा साहि मम दशा दशयेतया दशाम्युता तालेन तालम्युता ओ तालेन तालम्युता हृदिवं व्यग्रं हे मार्गे नयने हे जीवनं दुष्करं वै स्वरो न तालो वै आया हि श्याम तालेन तालम्युता तालेन तालम्युता तालेन तालम्युता अधुना क्रमः अस्ति स्पर्धायै नूतनगीतस्य उद्घोषणायाः। एतत् क्रमिकं च स्पर्धागीतं भविष्यति एतत्। बदरा बदरा छाए के झूले पड़ गए हाय के मेले लग गए ओए मच गई धूम रे आया सावन ओ झूम के आया सावन झूम के। वीक्षकाः भवन्तः जानन्ति एव एतस्य गीतस्य मौलिकः संस्कृतानुवादः अस्मभ्यं निश्चितावधिं यावत् अधोलिखिते संकेते प्रेषणीयः। दर्शकाः अधुना तत्र भवन्तः अवलोकयन्तु अष्टवर्षपूर्तिपराय 400तमाय अङ्काय प्रथितयशसां दर्शकानां च मङ्गलवचनपरां सन्देशावलीम्। सांस्कृतिक साप्ताहिक कार्यक्रम वार्तावली का ये 400वां अंक है और मुझे इस बात की बहुत खुशी है कि मेरी फिल्म ताल से जो ताल से ताल मिला का गीत है उसका भी संस्कृत में अनुवाद किया गया है। वार्तावली में तकरीबन हमारे हिंदी सिनेमा के बहुत से गाने दिखाए जा रहे हैं जो लोग बहुत चाव से देखते हैं और संस्कृत की महत्ता को भी समझते हैं और उसका आनंद भी लेते हैं। मैं चाहूंगा कि इस गीतों का संस्कृत अनुवाद प्रसारित होता रहे, मेरी और फिल्मों का, मेरी और गीतों का भी, जिससे कम से कम हमारी जो संस्कृत की प्रतिष्ठा है और लोकप्रियता है वो आगे बढ़े और हमारे फिल्मों का योगदान हो सके। और डीडी न्यूज पर संस्कृत के बहुत ही अच्छे विशेष कार्यक्रम जिसका नाम है वार्तावली, उसके 8 वर्ष तथा 400 खंड पूर्ण होने पर अनंत शुभकामनाएं और बधाई देता हूं। दूरदर्शन के मंच पर वार्तावली कार्यक्रम एक अनोखा प्रयास है जो संस्कृत भाषा और भारतीय संस्कृति को प्रोत्साहन दे रहा है। वार्तावली की इस महत्वाकांक्षा और उद्देश्य की मैं सचमुच सराहना करती हूँ। वार्तावली के 400 एपिसोड पूरे होने पर मैं हार्दिक अभिनंदन देती हूँ। शास्त्रावलिस्तंत्रावली साज्ञान विज्ञानावली भावावलिरौद्रावली मुद्रावली सौम्यावली वार्तावली वार्तावली जगन्मोहिनी वार्तावली। मम प्रिया वार्तावली अनुदिनं प्रस्तुतेः अभिनवाभिः नानाविधाभिः नवोन्मेषयुतां मनोज्ञताम् आदधाना इयं वार्तावली शतकपदानि उल्लङ्घ्य साहस्रं पदम् अधिरोहतु इत्यस्ति मदीया शुभकामना। वार्तावली के 400 अंक पूरे होने पर इस कार्यक्रम से जुड़े सभी ओजस्वी मित्रों को मैं डबलिन आयरलैंड से हार्दिक बधाई और साधुवाद देता हूं। वार्तावली के 8 वर्ष पूर्ण होने और 400वें अंक के प्रसारण के अवसर पर
मैं वार्तावली से जुड़े हुए समस्त अधिकारियों को, समस्त दर्शकों को, श्रोताओं को बहुत बहुत बधाई देता हूं। मैं दूरदर्शन और वार्तावली के सारे प्रोडक्शन टीम को बधाई देता हूं और मुझे उम्मीद है कि यह प्रसारण आगे कई वर्षों तक चलता रहेगा। वार्तावली संस्कृत पर आधारित एक अद्वितीय कार्यक्रम है। चाहे सुभाषितम हो या संस्कृत में समाचार या फिर लोकप्रिय हिंदी फिल्मी गीतों को संस्कृत में प्रस्तुत करना हो, ये सब बहुत अच्छी तरीके से, बहुत सुंदर तरीके से वार्तावली में प्रस्तुत हुआ है और ये कार्यक्रम कई नए मुकामों को हासिल करेगी। चरैवेति चरैवेति, चलते रहिए, मेरी ढेर सारी शुभकामनाएं। दूरदर्शन समाचार प्रसारण वाहिन्याः डीडी न्यूज चैनल संस्कृत वार्तावल्याः 8 वर्षेषु 400 कार्यक्रमः सफलतया आविश्वं प्रसारिता इति अस्माकं अमरवाणी समाराधकानां महत् प्रमोदस्थानं गौरवस्थानं च वर्तते। सर्वेभ्यः संस्कृत वार्तावली कार्यक्रम सदस्येभ्यः अनन्ताः शुभकामनाः। एते सन्देशाः वार्तावलीगणाय अमूल्य निधयः ननु संवृत्ताः। भवन्तः दर्शकाः अपि स्वकीय सन्देशान् सततं प्रेषयन्तु। संस्कृत गीतं शृण्वन्तः अनुज्ञापयन्तु च अस्मान्। चतुश्शततमी वार्तावली नः वः च मंगलाय कल्पतां। नमो नमः। हृदिदं व्यग्रं हे मार्गे नयने हे, हृदिदं व्यग्रं हे मार्गे नयने हे, जीवनं दुष्करम्